प्रिय विद्यार्थिनः भवतां भवतीनां च अस्मिन् अवसरे स्वागतं। सर्वप्रथम तु अहं भवतां सर्वेषां कृते संस्कृतसप्ताहस्य शुभकामनां ददामि। इदानीम् अस्माकं सम्पूर्णभारतवर्षे संस्कृतसप्ताह महोत्सव मन्यते। सर्वत्र विद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु सर्वत्र संस्कृतसप्ताहस्य कार्यक्रमाः प्रचलन्ति। अस्माकं विद्यालयेपि कार्यक्रमाणाम् आयोजनम् अभवत्। विगतदिवसे संस्कृतप्रदर्शिनी इत्यस्य आयोजनमपि अस्माकं विद्यालये अभवत्। अन्येपि कार्यक्रमाणाम् आयोजनम् अभवत्। एकं गीतं श्री जयभान महोदय गीतवान्। तत्र यत्किमपि कार्यक्रमाः आयोज्यन्ते तत् सर्वत्र अस्माकं विद्यालयस्य एव सन्ति। अद्य संस्कृते किम् अस्ति, संस्कृतभाषा उत्तमा भाषा किमर्थमस्ति, जनाः एतां भाषामेव देवानां भाषां किमर्थं वदन्ति इत्यस्य विषयमधीत्य भवतां समक्षे किञ्चित् वक्तुम् इच्छामि। ध्यानेन शृण्वन्तु। संस्कृतभाषा विश्वस्य प्राचीनतमा भाषा अस्ति। सर्वासां भाषाणां जननी अस्ति इति भवन्तः सर्वे जानन्ति न? कारणं संस्कृतभाषायाः विशालकाय शब्दकोश अस्ति। एतावत् शब्दकोश अन्यासु भाषासु नास्ति। आङ्ग्लभाषायां तु केवलं 13,000 शब्दाः एव सन्ति। अंग्रेजी भाषायां 13,000 शब्दाः सन्ति, परञ्च संस्कृतभाषायाम् अस्मिन् समये 102 अरब 78 करोड़ 50 लाख शब्दाः संस्कृतभाषायां सन्ति। अन्यासु कामपि भाषासु एतावत् शब्दकोशः नास्ति। विशालकाय शब्दकोशः अस्ति। संस्कृतभाषायाम् एकस्य शब्दस्य शताधिक पर्यायवाची शब्दाः भवन्ति। पर्यायशब्दाः एक शब्दस्य शताधिक पर्यायशब्दाः भवन्ति। अन्यसु भाषासु पर्यायवाची शब्दाः एतादृशाः न भवन्ति। संस्कृतभाषायाम् एका विशेषता इतोपि अस्ति। संस्कृतभाषायां न्यूनं वाक्येषु शब्देषु एव वाक्यनिर्माणं भवति। कम शब्दों में ही वाक्य का निर्माण हो जाता है। संस्कृत भाषायां लिंगत्रयं भवति। पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। अन्यासु भाषासु लिंगद्वयं भवति। पुल्लिंग, स्त्रीलिंग। परञ्च संस्कृतभाषा प्रकृत्याः अनुसरणं करोति। मानवजाति भवति। मनुष्यसमुदाये त्रयलिंगा भवन्ति। पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। इजडा भवति। पशु समुदाये अपि ये पशवः भवन्ति, तत्रापि लिंगत्रयं भवति। खच्चर भवति, खच्चरी नपुंसकलिंग भवति। ये अस्माकं शाकानि भवन्ति, शाकानि सब्जी, तत्रापि लिंगत्रयं भवति। कुम्भी नपुंसकलिंग अस्ति। पक्षी समुदाय अस्ति, पक्षिणः, तत्रापि लिंगत्रयं भवति। परञ्च ये अन्य भाषा सन्ति तत्र लिंग देवम् अस्ति। संस्कृत भाषायां लिंगत्रयम् अस्ति। या प्रकृत्यानुसरणं करोति। अन्य वचनं त्रयं भवति। वचनत्रयं भवति संस्कृत भाषायाम्। अन्यसु भाषासु वचनद्वयं भवति। एकवचन, द्विवचन, बहुवचन संस्कृत भाषायाम्। अन्यासु भाषासु एकवचन, बहुवचन। अस्माकं राम शब्द अस्ति। राम शब्दस्य द्विवचने के रूप भवन्ति। रामौ, रामाभ्यां, रामयो। यदि वयम् एतयोः उच्चारणं कुर्मः तो अस्माकं योग प्राणायाम अनायासेन भवति। सर्वथा एव भवति। करणस्य आवश्यकता नास्ति। अन्यः अस्माकं संस्कृतभाषायां 53 वर्णाः भवन्ति। 53 वर्णाः भवन्ति। तेषु वर्णेषु एक अनुस्वार भवति। अंग भवति न। एकः विसर्गः भवति। विसर्गः
यदि वयम् अनुस्वारस्य विसर्गस्य च प्रतिदिनं प्रयोगं कुर्मः तो अस्माकं कपालभाति भ्रामरी प्राणायाम अनायासे भवति। यथा वयं वदामः विसर्ग, ये पुल्लिङ्ग शब्दाः भवन्ति, सर्वे शब्दाः विसर्गान्त भवन्ति तेषां। पुल्लिङ्गे ये शब्दाः भवन्ति न संस्कृते ते तेषां पृष्ठे विसर्गः भवति। ये नपुंसकलिङ्ग शब्दाः सन्ति तेषां पृष्ठे मैं अनुस्वार मकार भवति या अनुस्वार भवति। यदि वयं नपुंसकलिङ्ग शब्दानां पुल्लिङ्ग शब्दानां प्रतिदिनम् उच्चारणं कुर्मः तो कपालभाति भ्रामरी प्राणायाम अनायासे भवति अस्माकं। यथा रामः, कपालभात्यां किं भवति? झटका भवति न, रामः, कृष्णः, श्यामः, दिनेशः, गणेशः भवति झटका। यत् भ्रामरी प्राणायाम भवति तत्र भंवरसदृश ध्वनिः आगच्छति, भंवरसदृश ध्वनिः। यदा भंवरा भवति न, भंवरा गुञ्जार करोति तथैव ध्वनिः आगच्छति। अंग अंग रामं रामं नासिका ध्वनिः आगच्छति। रामं श्यामं दिनेशं गणेशं तर्हि प्राणायाम अनायासेव भवति। संस्कृत पठनेन बहु लाभः जायते। कारण यौगिकी भाषा अस्ति, वैज्ञानिकी भाषा अस्ति। यदि वयं प्रतिदिनं संस्कृतेन सम्भाषणं कुर्मः, वार्तालापं कुर्मः तो अस्माकं शरीरे रुग्णाः नागच्छन्ति, वयं निरोगी भवामः। संस्कृत रुग्णानामपि निराकरणं करोति। यथा अहं वदामि एक्युप्रेशर पत्ति भवति, जानाति? एक्युप्रेशर पत्ति, एक्युप्रेशर एवं भवति न। एक एक्युप्रेशर पत्त्याः अपि कार्यं करोति संस्कृत भाषा। यदि वयं संस्कृतेन वदामः चेत् कथम्? एकं वाक्यं वदामि, अहं गृहं गच्छामि। अहं गृहं गच्छामि इति, अहं गच्छामि इति एकं वाक्यम् उक्तवान्, अहं गच्छामि इति। एतं वाक्यम् अहं बहु प्रकारेण वक्तुं शक्नुमः। अहं गृहं गच्छामि इति, गच्छामि अहं गृहम् इति, इत्यहं गृहं गच्छामि, गच्छाम्यहं गृहम् इति। वाक्य कति प्रकारेण अभवत्? चतुर्विध प्रकारेण वाक्यं निर्माणं कृतवान्। यदि वयं यदा वदन् अस्मि अहं वाक्यस्य निर्माणं भवति। यदा वदामः चिकित्सापत्ति एक्युप्रेशर भवति अस्माकं, गच्छाम्यः ध्वनिः पश्यतु, गच्छाम्यः वदन्तु सर्वे, गच्छाम्यः अहं, वदन्तु गच्छाम्यः अहं, वदन्तु गच्छाम्यः अहं, इत्यहं गच्छामि। ध्वनि जोर भवति न, बलेन वयं वक्तुं शक्नुमः। एक्युप्रेशर पत्त्याः कार्यमपि अस्माकं संस्कृतभाषा करोति। अत एव अस्माभिः संस्कृतेन वक्तव्यम्। यदि वयं प्रतिदिनं संस्कृतेन वार्तालापं कुर्मः, सम्भाषणं कुर्मः तर्हि अस्माकं यः शरीरे रोगाः भवन्ति तेषामपि निराकरणं भविष्यति। अन्य अस्माकं राष्ट्रस्य भी उद्धारं भविष्यति। वयं पुनः विश्वगुरु भवितुमर्हमः। कारणम् अस्माकं भारतस्य प्रतिष्ठे द्वे, संस्कृत संस्कृतिस्तथा। अस्माकं देशस्य प्रतिष्ठे द्वे, संस्कृत संस्कृतिस्तथा। भारतीय संस्कृति संस्कृति आश्रिता और भारतदेशस्य संस्कृति अस्ति सा संस्कृति एव आश्रिता अस्ति। कारणं सर्वप्रथम अस्माकं ये ग्रन्थाः सन्ति, साहित्यम् अस्ति, सर्वं संस्कृतविधं। संस्कृतभाषायामेव सन्ति। वेदाः सन्ति, पुराणानि सन्ति, उपनिषदाः सन्ति, अन्यापि बहवः ग्रन्थाः सन्ति, ये संस्कृतभाषायां लिखिताः सन्ति। यदि वयं संस्कृतभाषां पठामः तो संस्कृतग्रन्थानामपि पाठनं करिष्यामः। अस्माकं यः पुरातनसंस्कृतिः अस्ति सा संस्कृतभाषायां निहिता अस्ति। यदि वयं संस्कृतं न पठामः चेत् संस्कृतभाषायां या अस्माकं संस्कृतिः अस्ति तस्य ज्ञानम् अस्माभिः न भविष्यति। यदि अस्माभिः संस्कृतिज्ञानम् आवश्यकं
तर्हि संस्कृतस्य पाठनम् अति आवश्यकम्। भवन्तः सर्वे एवं चिन्तयतु, यदि संस्कृतस्य अवमाननं मम अवमाननं भविष्यति, संस्कृतस्य यः अपमानं करोति सः अपमानं मम अस्ति। संस्कृत अस्माकं संस्कृति अस्ति। विदेशेषु अपि जनाः संस्कृतं पठन्ति। नासा जानाति, नासा रिसर्च सेंटर ये अमेरिका देशे अस्ति, अंतरिक्ष अनुसंधान केन्द्रं। तत्र प्रथम कालांशतः संस्कृत अनिवार्य विषयरूपेण पाठ्यते। कारणं यदा नासा वैज्ञानिकाः अनुसन्धानकर्ताः अंतरिक्षे सन्देशं प्रेषयन्ति, यः यात्री गच्छति अंतरिक्षे तत्र सन्देशं प्रेषयन्ति। सन्देशम् आङ्ग्लभाषायां प्रेषितवन्तः ते। यदा अंतरिक्षे सन्देशं गतवान् तदा सन्देशस्य शब्दः अग्रे पृष्ठे अभवत्, आगे पीछे अभवत्। यदि शब्दाः अग्रे पृष्ठे भविष्यन्ति तो अर्थस्य अनर्थः तो भविष्यति ना, अर्थ बदल जाएगा। तदनन्तरं ते अन्यसु भाषासु सन्देशं प्रेषितवन्तः, तत्रापि शब्दाः अग्रे पृष्ठे अभवत्। पश्चात् ते संस्कृतेन सन्देशं प्रेषितवन्तः, तत्रापि संस्कृतस्य शब्दापि अग्रे पृष्ठे अभवत्। परञ्च संस्कृतस्य एका विशेषता अस्ति, यदि संस्कृतभाषायाः शब्दाः अग्रे पृष्ठे भविष्यन्ति अर्थ एकैव भवति। यथा अहं गृहं गच्छामि, तस्य अर्थः अस्ति मैं घर जामि। यदि अहं वदिष्यामि गच्छामि गृहम् अहं, तस्य अर्थः अपि किं भवति, मैं घर जामि। गृहं गच्छामि अहं, तस्य अर्थः अपि किं भवति, मैं घर जामि। तर्हि इदानीम् अन्तरिक्षस्य या भाषा अस्ति सा संस्कृतभाषा। नासा सैट् अस्ति, तत्रापि भवन्तः रिसर्च् कर्तुं शक्नुवन्ति गूगल् उपरि। तत्र किं भवति, सर्च् कृत्वा पश्यन्तु आधिकारिकी भाषा का अस्ति नासाया आधिकारिकी भाषा अस्ति संस्कृत भाषा। ते सर्वविध कार्यं संस्कृत भाषायां कुर्वन्ति। तत्र 60,000 ताडपत्राणि सन्ति, पाण्डुलिपिग्रन्थः, तस्य उपरि ते शोधकार्यं कुर्वन्ति। प्रतिवर्षम् अमेरिका देशे 50,000 संस्कृत विद्वांसः गच्छन्ति। इदानीं नासा रिसर्च सेंटर अमेरिका देशे तो प्रथम कालांशतः संस्कृत अनिवार्य विषयरूपेण पाठ्यते। परञ्च अस्माकं राज्यस्य देशस्य विडम्बना अस्ति, सर्वविधं ज्ञानम् अस्माकं पार्श्वे अस्ति, तथापि अस्माकं देशे जनाः संस्कृतं न पठन्ति। ते संस्कृत पठनात् भयभीताः भवन्ति, पलायनं कुर्वन्ति। यत्र ज्ञानम् अस्ति तत्र जनाः न गच्छन्ति, यत्र ज्ञानं नास्ति तत्र जनाः गच्छन्ति, अटन्ति। प्रिय विद्यार्थिनः, यावत्पर्यन्तं वयं संस्कृतेन न वदामः, संस्कृते भाषणं न कुर्मः, तावत्पर्यन्तं संस्कृतभाषायाः उद्धारं न भविष्यति, न भवतां भविष्यति। अत एव संस्कृतसप्ताहस्य 6ठं दिवसे अहं भवतां समक्षे एवमेव वदन् अस्मि कि भवन्तः सर्वे संस्कृतेन सम्भाषणं कुर्वन्तु, संस्कृतेन एव सर्वविधं कार्यं कुर्वन्तु, गृहजीवनमपि संस्कृतेन व्यतीतं कुर्वन्तु। तथैव संस्कृतभाषायाः उद्धारं भवताम् उद्धारं भविष्यति। भवन्तः संस्कृतं पठिष्यन्ति चेत् संस्कृतभाषायाः ज्ञानमपि भवतां भविष्यति, संस्कृति ज्ञानमपि भवतां भविष्यति इति उक्त्वा अहं भवतां वाण्यां विरामं करोमि। धन्यवादः।